रामो विग्रहवान् धर्मः साधु सत्य पराक्रमः राजा सर्वस्य लोकस्य देवानां मघवानिव। राम नाम तुल्यं जगति नातिरिच्य नाम। राम नामाधृत्यैव अहं निधि तिवारी कार्यक्रमस्योद्घोषिका सर्वेभ्यः श्रोतृजनेभ्यः स्वीय प्रणमाञ्जलिं समर्पयामि। श्रोतारः आयान्तु अस्मिन् राममय जगति संस्कृत साप्ताहिकीति मेलापक कार्यक्रमे मङ्गलाचरणेन सह एतस्य शुभारम्भं करिष्यामः। तावत् मम सहयोगिना पुनीत त्रिपाठिना श्रूयते सुभाषितानुभागः। दूरस्थोऽपि न दूरस्थो यो यस्य मनसि स्थितः यो यस्य हृदये नास्ति समीपस्थोऽपि दूरतः। अर्थात जो जिसके मन में निवास करता है वह उससे दूर होकर भी दूर नहीं होता, और जिससे मन से लगाव नहीं होता वह पास होकर भी दूर ही रहता है। प्रियाः संगीतानुरागिणः श्रोतारः, गीतेन नृत्येन च मनः आनन्दयुतो भवति। आनन्देन एव जीवनम् आह्लादकरं भूयात्। एतदर्थं कार्यक्रमस्यापि प्रसङ्गेन विना कथम् आरम्भः? आगच्छन्तु शृण्मस्तावत् प्रसङ्गानुभागं, यः गायति मम सहयोगी नरेन्द्र दत्त सेमवालः। ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तु तैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो। श्रोतृवृन्दाः, आगतः समयः साप्ताहिकी वार्तायाः देशविदेशयोः घटनां विषयं चावलम्ब्य किं वदति मम सहयोगिनी सुषमा शर्मा। शृण्मस्तावत्। प्रधानमन्त्रिणा नरेन्द्र मोदिना अशेष देशे बृहत् समर्थन कारणात् विकसित भारत संकल्प यात्रा फरवरी मासं यावत् प्रवर्तमानाय घोषणैका विहिता। भारतदेशेन लाल सागर सामुद्रिक मार्गे वाणिज्यिक जलपोतेषु आक्रमणेषु चिन्ताभिव्यक्ता। प्रोक्तं च यत् नौसैन्य जनाः सामुद्रिक मार्गाणां सुरक्षितकरण दिशि प्रयासरताः सन्ति। राष्ट्रपतिना द्रौपदी मुर्मू वर्यया महिला श्रमिकाः तासां सशक्ति यात्रायां सहयोगी उद्यमशील महिलानां अभिज्ञानाय समर्थनाय समाहूताः। गुजरात राज्ये वडोदरायां जलवात्यां नौका प्रवर्तनात् 6 छात्राणां मृत्युं प्रधानमन्त्रिणा शोकः अभिव्यक्तः। जनवरी मासं 22 तारिकायां अयोध्यायां रामलला प्राण प्रतिष्ठावसरे केन्द्र प्रशासनस्य कार्यालयम् अपराह्णे 2:30 यावत् पिहितं स्थास्यति। प्रियाः बान्धवाः, ज्ञान संवर्धनाय स्थिरतायै च गुरूणाम् उपदेशानां प्रत्येकस्मिन् समये आवश्यकता भवत्येव। तावदेव ज्ञान विज्ञान प्रभागेऽपि भवतां सकल ज्ञान संवर्धनाय उपस्थिताः सन्ति श्री लाल बहादुर शास्त्री राष्ट्रिय विश्वविद्यालयस्य दर्शन विभागस्य प्रसिद्धाः दार्शनिकाः। अस्माकं सहयोगी युवराज भट्टराई तेषां परिचयं दत्त्वा साक्षात्कार प्रभागेऽस्मिन् उपस्थितो वर्तते। तावत् शृण्वन्तु श्रोतारः। नमो नमः। प्रिय श्रोतारः, अद्यतने कार्यक्रमे अस्माभिः सह संवादार्थम् अतिथिरूपेण उपस्थितो वर्तते संस्कृत समाराधन तल्लिनः संस्कृत मनीषी महान् दार्शनिकः प्रोफेसर जवाहरलाल वर्यः, यो हि श्री लाल बहादुर शास्त्री केन्द्रीय संस्कृत विश्वविद्यालयस्य सर्वदर्शन विभागे आचार्यत्वेन कार्यपरो वर्तते।
अपि च एतेन महोदयेन विविधेषु अन्ताराष्ट्रियेषु राष्ट्रियेषु च सम्मेलनेषु समारोहेषु च प्राच्यविद्यायाः प्रस्तवनं विधाय आधुनिक परिप्रेक्ष्ये संस्कृत वाङ्मयस्य उद्यानं सौरवान्वितं क्रियते। आचार्यवर एतस्मिन् विशिष्टे संस्कृत साप्ताहिकी कार्यक्रमे तत्र भवते आकाशवाणी पक्षतः अकैतवं हार्दं स्वागतं व्याहरामि। नितान्तमेव प्रसीदामि स्वस्ति भवते यो विदुषे। आचार्यवर सर्वादौ विज्ञापयतु यत् किमर्थं च पठनीयं जनैः दर्शनम् इति। शोभनः प्रश्नः कृतः भवता पृष्टं किमर्थं पठनीयम्। एवं तत्र किमर्थं पठनीयम् इत्यस्य समाधानद्वयमस्ति। एवं प्रथमं तावत् लौकिकं समाधानं। यत्र विषयरूपेण दर्शनस्य अध्ययनं क्रियते तर्हि तस्य प्रयोजनं तु वर्तते वृत्तिलाभः। एवं तत्कृते भारत सर्वकारस्य प्रशासनिक सेवासु विविधेषु महाविद्यालयेषु विश्वविद्यालयेषु शिक्षण संस्थासु अवकाशः दरीदृश्यते। एवं द्वितीयं तावत् यथा दर्शन पदस्य अर्थेन स्पष्टो भवति प्रेक्षणार्थं प्राचीन भारतीय ज्ञान परंपरायाः परिज्ञानं दर्शनमन्तरा न भवितुमर्हति। एवं अस्तु आचार्य, अहं प्रष्टुमिच्छामि यत् साम्प्रतिकेऽस्मिन् सूचना प्रौद्योगिकीय युगे दर्शनाध्ययनस्य को लाभः। वस्तुतः इयं तु प्राचीना विद्या यथा भवद्भिः प्रतिपादितं, तर्हि किमौचित्यं सम्प्रति अस्याः विद्यायाः तद्विषये प्रतिपाद्यताम्। सत्यं, वस्तुतः अस्य समाधानमपि द्वयं वर्तते। एवं प्रथमं तावत् दर्शनशास्त्रस्य अध्ययनस्य साम्प्रतिके युगे अधिकावश्यकता वर्तते। यतोहि औषधसेवनं यथा एकेन दृष्टान्तेन वक्तुं शक्यते। औषधसेवनं जनाः किमर्थं कुर्वन्ति? सामान्यजनानां कृते औषधसेवनस्य आवश्यकता कदा भवति? यदा रोगः भवति, रोगस्य आधिक्यं भवति। तद्वदेव दर्शनशास्त्रं केवलम् आध्यात्मविद्यायाः एव उपदेशं न करोति, अपि तु नैतिकशिक्षायाः, लौकिकव्यवहारस्य, अहिंसा प्रतिष्ठायां वैरत्यागः इत्यादीनामपि उपदेशः दर्शनशास्त्रे निहितं वर्तते। अतः नैतिक उन्नयनाय दर्शनशास्त्रस्य अध्ययनं विधेयम् इति प्रथम समाधानम्। अपरं तावत् जीवने जनानाम् असन्तोषः, धनलोलुपता, चौर्यादीनां भावना अधिका दृश्यते। तेषां निवारणम् अथ च प्रौद्योगिकी युगेऽपि नैतिकतादीनां गुणानां संरक्षणार्थं दर्शनशास्त्राणाम् अध्ययनम् आवश्यकम्। आधुनिक संसाधनं विना शास्त्राणां प्रचारं प्रसारं योगक्षेमं नैव भवितुमर्हति। अतः उभयदृष्ट्यापि दर्शनशास्त्रस्य अध्ययनम् आवश्यकम् इति अस्ति मम मतिः। प्रौद्योगिक्या सह अस्य दर्शनस्य अपि समन्वयः भवेत्, तद् भवद्भिः अत्र प्रतिपादितं। महोदय, अहं प्रष्टुमिच्छामि यत् प्राच्यदर्शनं पाश्चात्यरिटेक्। मान्य महोदय, अहं प्रष्टुमिच्छामि यत् प्राच्यदर्शनं पाश्चात्यदर्शनात् कथं विशिष्यते, कृपया उच्यताम्। अस्तु, सम्यक् भवद्भिः पृष्टम्। वस्तुतः प्राच्यदर्शनं साक्षात् ऋषीणाम् उपदेशः उपनिषद्मूलकत्वात् अस्माकं यत् भारतीयदर्शनमस्ति तत् आर्षदर्शनम् इति पदेन वक्तुं शक्यते। सत्यम्। वस्तुतः पाश्चात्यदर्शनानां दार्शनिकानां वा विषयः यद् वर्तते तत्तु बौद्धिक विचारपरः भवति। ये भूतभौतिकादयः पदार्थाः विद्यन्ते तेषां विषये, तेषाम् उत्पत्ति कथं, कदा, केन माध्यमेन इत्यादि तद्विज्ञान विषये विचारः तेषां मुख्यं प्रतिपाद्यम्। अस्माकं भारतीय दर्शनं केवल भूतभौतिक पदार्थानां विश्लेषणं विचारः न करोति, अपि तु आध्यात्म चिन्तनं, नैतिक शिक्षायाः तत्र समावेशः, जनानां तत्र अहिंसादि, अहिंसा सत्यस्ते ब्रह्मचर्यादि यत् मौलिकं तत्त्वमस्ति तेषामपि उपदेशः भारतीय दर्शनस्य विषयः वर्तते। अतः एव
पुरुषार्थ चतुष्टयम् अत्यन्तमेव अस्य भारतीय दर्शनस्य प्रतिपाद्य विषयेषु वैशिष्ट्यं वर्तते। पुरुषार्थ चतुष्टयम् धर्म अर्थ काम मोक्ष ततः परम कर्मण्येवाधिकारस्ते मा फलेषु कदाचन कर्म सिद्धान्तः अस्माकं वैशिष्ट्यं वर्तते। एवं पुनर्जन्म व्यवस्था एवं पुनर्जन्म कृते कीदृशं कर्म भवति, कीदृशं कर्मफलं भवति, कर्मफलस्य प्रभावः कीदृशः भवति इत्यादि विचारः अस्ति अस्माकं भारतीय दर्शनस्य। तत्र वक्तुं शक्यते वैशिष्ट्यम्। एवं भवद्भिः प्रोक्तं यत् भारतीयं दर्शनं पारलौकिकम् इहलौकिकम् उभयमपि चिन्तयति, परं पाश्चात्यम् आधिक्येन इहलौकिकमेव चिन्तयति। इहलौकिकमेव। अस्तु मान्य, अहम् अत्र प्रष्टुमिच्छतीः च साकं भवतः सम्पर्कः निरन्तरं जायते। अतः ज्ञातुमिच्छामि यत् तेषां भारतीयदर्शनं प्रति कीदृशः दृष्टिकोणः, तेषां मेलने च भवतः कीदृशोऽनुभवः कृपया उच्यताम्। अस्तु, अयमस्ति महत्वपूर्णः विषयः। वस्तुतः ये उदीयमानः दार्शनिकः शोधार्थिनः सन्ति तैः साकं मम मेलनं भवति। तेषां यत् चिन्तनमस्ति, तेषां मनसि ये विचाराः तत्र भवन्ति, एवं तेषाम् उद्भावनमपि ते कुर्वन्ति। तान् दृष्ट्वा अहम् अनुभवामि यत् भारतीय दर्शनेषु यत् सूक्ष्मं तत्त्वमस्ति, एवं तेषां प्रसारः आधुनिक जनानां कृते, इत्युक्ते आधुनिक विषयस्य ये वेत्तारः सन्ति तेषु तस्य सम्प्रेषणं भवेत्। कथं भविष्यति तत्? यथा अस्माकं न्यायादि दर्शनेषु बहवः विषयाः सन्ति। योग दर्शने, औषध दर्शने, आयुर्वेदादि दर्शने, मीमांसा दर्शने छात्राः वदन्ति यत् आधुनिक विषयैः साकम् अनुसन्धानं भवेत्। योग विभागीयाः छात्राः तत्र परीक्षण दृष्ट्या भूतले गत्वा तत्र अनुसन्धानं कर्तुम् इच्छन्ति। मीमांसा विषयस्य अध्येतारः यज्ञादीनां जनानां मध्ये तत्र गत्वा तस्य प्रयोगं कृत्वा अनुसन्धानं कर्तुम् इच्छन्ति। अन्य नवीनाः उदीयमानाः ये शोधार्थिनः सन्ति ते रुचिमन्तः सन्ति दर्शनम्। अतीव रुचिमन्तः। अस्तु, अन्तिमं तावत् अहं प्रष्टुमिच्छामि। महोदय, श्री लाल बहादुर शास्त्री केन्द्रीय विश्वविद्यालये भारतीय दर्शनस्य कानि अङ्गानि पाठ्यन्ते? वैश्विक स्तरे भारतीय दर्शनस्य प्रसारार्थं तत्र किं किं विधीयते तद्विषये किञ्चित् प्रतिपाद्यताम्। अस्तु, अतीव महत्वपूर्णः प्रश्नः। तत्र किमस्ति, अस्माकं विश्वविद्यालये दर्शन शास्त्र पीठः वर्तते। एवं तस्मिन् दर्शन शास्त्र पीठे 8 विभागाः सन्ति। एवं तत्र जैन दर्शनं, बौद्ध दर्शनं, सांख्य दर्शनं, न्याय दर्शनं, वैशेषिक दर्शनं, योग दर्शनं, मीमांसा दर्शनं, वेदांत दर्शनं, वेदांतो नाम अद्वैत वेदांत दर्शनं, विशिष्टाद्वैत वेदांत दर्शनम्। एवं इति भारतीय दर्शनस्य सर्वेषाम् अंगानां पठन पाठनं तु भवति। एवं द्वितीयं तावत् दर्शनशास्त्रस्य प्रचारे प्रसारे अस्माकं विश्वविद्यालयः किं करोति इत्यस्मिन् विषये अवश्यमेव वक्तुम् इच्छामि। अस्माकं विश्वविद्यालये ये आचार्याः सन्ति ते निश्चप्रचम् अन्ताराष्ट्रिय स्तरे तेषां ख्यातिः वर्तते। बहवः आचार्याः एतादृशाः सन्ति ये बाह्य पाश्चात्य देशेषु गत्वा तत्र अध्यापनमपि कृतवन्तः। प्रातः 10 वादनात् अत्र विश्वविद्यालये पाठयन्ति, ततोपि प्रातः 7 वादनात् 9 वादनं यावत्, अपराह्ने 5 वादनात् 8 वादनं यावत् स्वगृहे अपि अध्यापयन्ति। शोधकार्यं कुर्वन्ति। बहुषु विश्वविद्यालयेषु अन्ताराष्ट्रिय संस्थानेषु ते गत्वा अस्माकं विश्वविद्यालयस्य प्रातिनिध्यं कुर्वन्ति। अतः निश्चयेन दर्शनशास्त्रस्य प्रचाराय प्रसाराय अस्माकं विश्वविद्यालयाः सन्नद्धाः सन्ति इत्यत्र नास्ति लेशोऽपि संशयः। अस्तु महोदय, तत्र विश्वविद्यालयेन भारतीयं दर्शनं विश्वमञ्चे दोधूयमानं क्रियते इति भवद्भिः प्रतिपादितम्। एतत् शोभनं। भवद्भिः साक्षात्काराय नैजः समयः अत्र कल्पितः। एतदर्थं
भवते धन्यता वचांसि समर्पयामि। मत्पक्षतः अपि अयम् अवसरः मह्यं प्रदत्तः भवद्भिः संस्थाभिः, अतः मत्पक्षतः अपि भूयांसि धन्यवाद वचांसि विनिवेद्य सर्वान् प्रणम्य अत्रैव विरमामि। धन्यवादाः, नमस्काराः, नमो नमः। श्रोतारः, संस्कृत जगता सम्बद्धाः विभिन्नाः कार्यक्रमाः, कार्यशालाः इत्यादयाः च निध्याय प्रस्तूयते सम्प्रति संस्कृत दिग्दर्शन प्रभागः। अयम् अनुभागः कथ्यते मम सहयोगिना पुरुषोत्तम शर्मणा। नवदिल्ली स्थितस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरे निर्माण विश्वविद्यालयस्य संयुक्त तत्त्वावधाने राष्ट्रिय शैक्षिक परिसंवाद कार्यक्रमः समायोजितः। बुधवासरात् शुक्रवासरं यावत् आयोजिते अस्मिन् कार्यक्रमे शिक्षाविदैः विद्वद्भिश्च भारतीय यान प्रणाल्याः क्रियान्वयने उपहूतयः समाधानोपायाश्च परिचर्चिताः। केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रयागराजस्थे गंगानाथ झा परिसरे प्रयागराज मेला प्राधिकरणस्य संयुक्त तत्त्वावधाने भारतीय ज्ञान परम्परामाश्रित्य 5 दिनात्मिका राष्ट्रिय कार्यशाला समायोजिता। जनवरी 14 दिनात् 18 दिनं यावत् आयोजितायाम् अस्यां कार्यशालायां प्रतिभागिभिः अहमहमिकया प्रतिभागो भजितः। प्रियाः संस्कृत श्रोतारः, दिग्दर्शन प्रभागात् अनन्तरम् आयान्तु प्रभागः समायातः बालवल्लर्याः। प्रभागं प्रतिपादयति मम सहयोगिनी साधना शर्मा। बालाः कथं सन्ति? सत्यम्, अद्य अतिशैत्यं वर्तते। शैत्ये वयं द्राक्षाफलं खादामः खलु? अद्य अहम् एकां कवितां श्रावयामि। कवितायाः शीर्षकः अस्ति आम्लं द्राक्षाफलम्। एकः शृगालः वनं गच्छति, पिपासा बुभुक्षया वनं गच्छति, तत्र गच्छति किमपि न लभते, इतोऽपि गच्छति किमपि न लभते। शान्तः जायते खिन्नः जायते, शान्तः जायते खिन्नः जायते। वामतः पश्यति, दक्षिणतः पश्यति, अग्रतः पश्यति, पृष्ठतः पश्यति। स्वेदः जायते, तृषा च जायते। पश्यति द्राक्षालताम्, सः पश्यति द्राक्षालताम्। एकवारम् उत्पतति, द्विवारम् उत्पतति, त्रिवारम् उत्पतति, पुनः पुनः उत्पतति। स्वेदः जायते, क्षमश्च जायते। आम्लं द्राक्षाफलम्, आम्लं द्राक्षाफलम्, आम्लं द्राक्षाफलम्, आम्लं द्राक्षाफलम्। श्रोतृवृन्दाः, राष्ट्रिय भाषाम् आधृत्यैव वैविध्यतायाम् एकता दरीदृश्यते। भाषा मनोभावस्य विनिमयस्य साधनभूतास्ति। तर्हि कस्यां भाषायां किं किं कथयन्ति जनाः? वाक्यानि कथयति मम सहयोगिनी मुदिता वेतालः। प्रथमं वाक्यमस्ति आयुर्वेदः प्राचीनतमा भारतीया चिकित्सा पद्धतिः विद्यते। पहला वाक्य है आयुर्वेद प्राचीनतम भारतीय चिकित्सा पद्धति है। राजस्थानी में आयुर्वेद भारतेरी पुरानी चिकित्सा पद्धति है। द्वितीयं वाक्यमस्ति आचार्यौ चरक सुश्रुतौ प्रसिद्धौ आयुर्वेद वैद्यौ आस्ताम्। दूसरा वाक्य है आचार्य चरक और सुश्रुत आयुर्वेद के प्रसिद्ध वैद्य थे। राजस्थानी में इनरा प्रसिद्ध वैद्य आचार्य चरक और सुश्रुत हा। तृतीयं वाक्यमस्ति आचार्यः सुश्रुतः शल्य चिकित्सायाः प्रवर्तको विद्यते। तीसरा वाक्य है आचार्य सुश्रुत शल्य चिकित्सा के जनक कहलाते हैं। राजस्थानी में आचार्य सुश्रुत शल्य चिकित्सारा जनकः। धन्यवादाः। प्रियाः बान्धवाः, इदानीम् अत्रैव अवसानं कुर्मः। कार्यक्रमस्यास्य अग्रिमे सप्ताहे नवाङ्कमेकम् आदाय पुनरागमिष्यामः। नमो नमः।